किङ्गिग्गस्विद्वनम् वनग्गस्वित्किङ्गिग्गस्विद्वनम् स्विद्वनम् वनग्गस्वित्स्विद्वनङ्गः को वनग्गस्वित्स्विद्वनङ्गः वनङ्गः को वनम् वनङ्ग उसस उको वनम् वनङ्ग उसः क उसस उकः क उस वृक्षो वृक्षः स उकः क उस वृक्षः स वृक्षो वृक्षः स वृक्ष आसा स वृक्षः स वृक्ष आसा वृक्ष आसा स वृक्षो वृक्ष आसयतो यत आस वृक्षो वृक्ष आसयतः आसयतो यत आसासयतो द्यावा पृथिवी द्यावा पृथिवी यत आसासयतो द्यावा पृथिवी यतो द्यावा पृथिवी द्यावा पृथिवी यतो यतो द्यावा पृथिवीरिष्टदक्षुर्निस्तदक्षुर्द्यावा पृथिवी यतो यतो द्यावा पृथिवीरिष्टदक्षुः द्यावा पृथिवीरिष्टदक्षुर्निस्तदक्षुर्द्यावा पृथिवी द्यावा पृथिवीनिष्टदक्षुः द्यावा पृथिवी द्यावा पृथिवी निस्तदक्षुरिति तदक्षुः मनीषिणो मनसा मनसा मनीषिणो मनीषिणो मनसा पृच्छत पृच्छत मनसा मनीषिणो मनीषिणो मनसा पृच्छत मनसा पृच्छत पृच्छत मनसा मनसा पृच्छतेदित् पृच्छत मनसा मनसा पृच्छतेत् पृच्छतेदित् पृच्छत पृच्छतेदुदत्तद्वित् पृच्छत पृच्छतेदुदत् इदुदत्तद्विदिदुकद्यद्यत्तद्विदिदुकद्यत् ऊय्योम् तद्यद्यत्तद्यदध्यतिष्ठदध्यतिष्ठद्यत्तद्यदध्यतिष्ठद् यदध्यतिष्ठदध्यतिष्ठद्यद्यदध्यतिष्ठद्भुवनानि भुवनान्यद्यतिष्ठद्यद्यदध्यतिष्ठद्भुवनानि अध्यतिष्ठद्भुवनानि भुवनान्यध्यतिष्ठदध्यतिष्ठद्भुवनानि धारयन् धारयन् भुवनान्यध्यतिष्ठदध्यतिष्ठद्भुवनानि धारयन् अध्यतिष्ठदित्यधि अधिष्ठद् भुवनानि धारयन् धारयन् भुवनानि भुवनानि धारयन् धारयन्निधारयन् याते देयायाते धामानि धामानि देयायाते धामानि ते धामानि धामानि ते धामानि परमाणि परमाणि धामानि ते धामानि परमाणि धामानि परमाणि